नमो अरहं ज्योति हम सं झं वं र य स क्षां क्षीं क्षूं छें छें चौं चौं झं झ क्षीं रां ह्रीं ह्रूं ह्रीं ह्रीं ह्रों ह्रौं ह्रं ह्रां द्रां द्रीं द्रव द्रव मूर्ति भगवते श्रीमते षडस्माकं श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। वयमस्माकं सर्वेषां कार्यसिद्ध्यर्थं सर्वनिर्माणार्थं श्रीमद्भगवद्गीता नमो नमः। अस्माकं श्री शान्ति भट्टारक पात्रसर सज्जन शिवलाभिलाभिस्तु सद्धर्म स्वशिष्य परशिष्य वर्गा प्रसिद्धं नः। ओम विश्वादय श्री वर्धमान पर्यन्ता चतुर्विंशति भगवन्ता सर्वज्ञः परमङ्गलनामधेय अस्माकं सर्वेषां इहामुच्च सिद्धिं दद्मन्तु सद्धर्म कार्येषु इहामुच्च सिद्धिं प्रयच्छन्तु नः। ओम नमो ते भगवते श्रीमते श्रीमद् श्रीमद् दिव्यतेजमूर्तये प्रवणमुक्ताय द्वादश सहिताय अनंत चतुर्सहिताय समोसर्गज्ञानक्षुताय अष्टादश दोषरहिताय षट्चत्वारिंशत् संयुक्ताय परमेश्वर पवित्राय सम्यक ज्ञानाय स्वयं सिद्धाय मुक्ताय परमात्मने परम सुखाय त्रिलोकहिताय अनंत संसार चक्र प्रदाय अनंत ज्ञान दर्शक सुखास्पदाय त्रिलोक संकराय सत्यज्ञानाय सत्यरूपाय ब्रह्मणवंडिताय ऋषियाय सर्वक्षणिका प्रपंच संकोच विनाशनाय घातिकर क्षयकराय अजराय अभवाय अस्माकं संत शिरोमणि आचार्य भगवत विद्यासागराणां परम पूज्य गुरुदेव सुधागराणां परम पूज्य गुरुदेव विद्यासागर सागराणां समस्त तुषाराणां स्वास्थ्यावर्तम् एवं अस्माकं तस्य प्रवणावसरे अस्माकं उत्तम धर्मश्रीवसरे अस्माकं अद्य शांतिधारक पुण्याल परिवार अस्माकं श्रीमती भूलीबाई जी, रमेश जी, सुलोचना जी, सुमित जी, संजय जी, आयुष जी, शेफाली जी, सिद्धि सिद्धांत समस्त समुद्र परिवारस्य अस्माकं अद्य शांतिधारा कृता परिवार श्रीमान सुरेश जी, रीना जी, श्री ऋषिका जी, पूरक जी एवं समस्त सामला परिवारस्य अस्माकं अद्य शांतिधारा पूजन पुण्यालय परिवार श्रीमान अखिलेश जी, ललिता जी, रूपल जी, विलास जी, प्रीति जी, संतोष जी, आशा जी समस्त परिवारस्य अस्माकं श्रीमती रतनबाई जी सेठ स्वास्थ्य हेतु एवं अस्माकं अद्य श्रीमान जितेन्द्र जी पापड़ीवाल परिवारस्य एवं अस्माकं अद्य उपस्थित सर्वेषां अभिषेक शांतिधारा कर्ता श्रोता परिवाराणाम् अस्माकं श्रीमती रूपल समाज निवासिनाम् अस्माकं श्रीमती अस्माकं शिवनाम सर्वदोष रोग शोक भय पीड़ा विनाशनं भवतु।